नमामि स्कन्दमाता स्कन्दधारिणी समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्फुच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुताम् सुरासुरेन्द्रवन्दिता यथाथ निर्मलाद्भुता अतर्क्यरोचिरुविजा विकारदोषवर्जिता मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचिता नानालङ्कारभूषिता मृगेन्द्रवाहनाग्रजा सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणम् सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनी शुभा पुष्पमालिनीं सुवर्णकल्पशाखिनी तमो अन्धकारयामिनीं शिवस्वभावकामिनी सहस्रसूर्यराजिकां धनजयोऽग्रकारिकाम् सुशुद्धकालकन्दला सुभृडवृन्दमज्जुला कन्दला प्रजायिनी प्रजावती नमामि मातरं सती स्वकर्म कारणे गतिम् हरिप्राय च पार्वती अनन्त कान्तिदां पुनः पुनः जगद्दितं नमाम्यहं सुरर्चिता जयेश्वरी त्रिलोचने प्रसीददेवि पाहि मा